गुहावाय मातु हिरण्य मावो सर्वलोकः सदा सर्वलोकः सर्वदासुरनाथामुनिः साधुने नमः ओम अय्ये नमः पुरुषोत्तम नमः महाराजः ओम आयनः ममजनः मयनः गणपतः कुशीराराधनः ओमलाने नमः ग्रहपुत्रः सर्वदोषोदकः प्रकाशमानः समग्रप्रदानः विकलानाथकलकलां प्रभवपरिकरणः मावडन्तानः नदिविज्ञानः नैसर्गिकविज्ञानः मुक्तिदान नामदेवनालायजन्मः नवदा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 व
प्रभाव भाग्याब्दे भाग्याब्दे जिंद्रिका नमः तदितकै गणाकरणः भोगापर्वतमूले रमतारुणामहेश्वरः महाकाले महाक्राज महाद्रवः महागणः महागणः क्षरा क्षणात्मके महासरोवरे शिवां सुतागणः दुर्गात् महाभोगः शुभगाय महावतमकर्मः महात्मके महासभव सत्यापर्वतः महाद्रवः